क्षत्रस्य राजा वरुणाधिराजः नक्षत्राणागंशदभिषक्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः ॐ यवैदाः ब्रह्मणो वेद बृहस्पति प्रसूता सानमुञ्चन् पदो हसः यवैदाः ब्रह्मणो वेदामृतेनामृताम्बरीं तस्मै ब्रह्मज ब्रह्माज आयुकीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मणार्षे उद्धरेत् ब्राह्मणा वै दर्पा देवताः सर्वाभिरेवैनं देवताभिर्धरति यावदीर्वै देवताः सा सर्वा वेदविधिं ब्राह्मणे वदन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवेदिवे नमस्कुर्यान्नास्त्रीलङ्कीर्तयेदेता देवदेवताः प्रीणाति पर्याप्त्यानन्तरायाय सर्वस्वमोतिरात्रवत्तमहद्भवति सर्वस्याप्त्यै सर्वस्येच्यै सर्वमेव तेनाप्नोति सर्वं जयति नित्यविनिगमा भवति शतमिति शतं दीर्घमायुर्मरुदयेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतं दीर्घमायुः आयुर्दा अग्ने हविषाजुजाना धृतप्रतीको धृतियो निरेधि धृतं पीत्वा मृदुजार्गव्यं विदेव पुत्रमभिरक्षता देमो पर्याप्त्यानन्तरायाय सर्वस्वमोतिरात्रवत्तमहद्भवति सर्वस्याप्त्यै सर्वमेव तेनाप्नोति सर्वं जयति शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति